वेलकम टू ईपीजी पाठशाला। मम नाम जय रामकृष्ण इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरस्य स्त्री प्रत्यय प्रकरणम् अविभाव प्रकरणं च समाश्रित्य दशमं पत्रं प्रवर्तते। तत्र अविभाव समास प्रकरणे उपसर्जनं पूर्वम् एकविभक्ति चापोर्निपाते इति सूत्रद्वय विचारः इत्यंशं समाश्रित्य पाठः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, उपसर्जनं पूर्वम् इति सूत्रस्य लघुव्याख्यानं, शेखररीत्या तत्सूत्रार्थविचारः, ततः एकविभक्तिचापोर्निपाते इति सूत्रस्य लघुव्याख्यानं, शेखररीत्या एतत्सूत्रार्थविचारः, अन्ते पाठस्य सारः इत्येवं रीत्या अस्मिन् पाठे सूत्रद्वयार्थः विचारयिष्यते। अतीते पाठे अव्ययं विभक्ति इत्यादि सूत्रार्थ विचारः संपन्नः। अव्ययम् इति योगः विभज्यते इति भाष्यकार असम्मतिः तत्र प्रदर्शिता। ततः प्रथमानिर्दिष्टं समासोपसर्जनम् इत्यादि सूत्रार्थः विचारितः। तत्र समासपदं समासविधायकशास्त्रपरम् इति निरूपितं। राजकुमारी श्रुतः इत्यत्र कुमारी शब्दस्य पूर्णिपातापत्रिवारिता, पूर्वकायः इत्यादौ पूर्वादीनां शब्दानां उपसर्जनत्वसाधनम्, अर्थगत अपराधान्ये उपसर्जनत्वमिति मतनिराकरणम् इत्येवमाद्याः अंशाः विस्तरेण विचारिताः अतीते पाठे। सम्प्रत्यस्मिन् पाठे उपसर्जनं पूर्वम् इति सूत्रार्थः विचार्यते। राज्ञः कुमार्याः इत्यत्र परिनिष्ठितविभक्त्या समासे कुमारी शब्दस्य पूर्णिपातापत्तिवारणं, ततः एकविभक्तिचापोर्निपाते सूत्रार्थ विचार्यते। परिनिष्ठितविभक्त्या प्रथमान्तेन च विग्रहे भाष्य प्रामाण्यं, नागेशसिद्धान्ते समासापेक्षया नियतविभक्तिकस्य उपसर्जनत्वमिति, अन्यथा सभार्य इत्यत्र ह्रस्वनापत्तिरित्येवमाद्याः अंशाः अस्मिन् पाठे निरूपयिष्यन्ते। आदौ उपसर्जनं पूर्वम् इति सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां द्वितीयाध्यायस्य द्वितीयस्मिन् पादे 30तमं सूत्रमिदम् उपसर्जनं पूर्वम् इति। अत्र प्राक् कडारात् समासः इति सूत्रात् समासपदम् अनुवर्तते, तच्च सप्तम्यन्ततया विपरिणम्यते। उपसर्जनसंज्ञकं नाम सूत्रार्थ एवं भवति, उपसर्जनसंज्ञकं पदं समासे पूर्वं प्रयोज्यम् इत्यर्थः सिद्ध्यति। उपसर्जनस्य परप्रयोगवारणाय इदं सूत्रम्। अत्र प्रश्नः कः इत्युक्ते, इदं सूत्रं मास्तु उपसर्जनं पूर्वं भवति इति सूत्रस्य अभावेपि कृष्णश्रितः इत्यादि सर्वत्रापि कृष्णशब्दस्य श्रितकृष्ण इत्येवं रीत्या नैव भवति। अतः सूत्र यतोहि प्रयोगाः यथा सन्ति, प्रयोगाः कथं सन्ति इत्युक्ते कृष्णश्रितः इत्येव, श्रितकृष्ण इति नास्ति, राजपुरुषः पुरुषराज इति नास्ति। अतः सूत्रस्य का आवश्यकता इत्युक्ते उपसर्जनस्य कदाचित् भवदुक्तं सत्यं परप्रयोगे अपि स्यात् तद्वारणार्थमिदं सूत्रम्। येषां मते वाक्यमेव समासः, तत्र वाक्यस्य अनियतक्रमः, अतः तद्विकारः समासोऽपि तथा स्यात् सूत्रारम्भे। केचन किं वदन्ति इत्युक्ते वाक्यमेव समासः, समासे इति पृथक् पदार्थः कोऽपि नास्ति, वाक्यमेव समासः। तर्हि वाक्ये तु तत्र नियतक्रमः नास्ति, यथेच्छं तत्र अहं ग्रामं गच्छामि, ग्राममहं गच्छामि, गच्छामि अहं ग्रामम् इत्येवं रीत्या अनियतक्रमः भवति। तद्वाक्यविकारः समासोऽपि अनियतक्रमः स्यात्, तद्वारणार्थम् उपसर्जनं तु पूर्वमेव भवति, न कदाचित् परप्रयोगः तस्य भवति इत्यर्थमिदं सूत्रम्। यथा कृष्णश्रितः, अत्र कृष्णं श्रितः इति लौकिकविग्रहवाक्यम्। अलौकिके विग्रहवाक्ये कृष्ण अं श्रितासु इति स्थिते द्वितीया श्रितातीत पतितगतात्यस्थ प्राप्तापन्नैः इति सूत्रेण द्वितीया तत्पुरुषसमासो भवति। तेन कृष्ण अं श्रितासु इत्यस्य समुदायस्य कृत्यन्तसमासस्य सूत्रेण प्रातिपदिकसंज्ञा, तेन सुपो धातुप्रातिपदिकसूत्रेण सुपः लुकि कृष्ण श्रित
सुप्रत्यय ऋतुसर्गे च कृष्णश्रितः इति। अत्र प्रथमानिर्दिष्टं सावसर्जनम् इति सूत्रेण द्वितीया विभक्त्यन्तस्य पूर्णिपातः क्रियते इत्येवं रीत्या अस्य उदाहरणं भवति। अत्र शेखरकाराः उपसर्जनं न उपसर्जनं पूर्वं समास इत्यधिकृतं योग्यताबलेन सप्तम्या विपरिणम्यते तदाह समासे इति। न च राज्ञः कुमार्याः इति परिनिष्ठितविभक्त्या समासे कुमार्याः अपि पूर्णिपातापत्रिति वाच्यं। षष्ठ्यन्तयोः समासे अर्थाभेदात् प्रधानस्यापूर्णिपातः इति भाष्येण समाधानात्। अर्थाभेदात् अर्थस्य नाम प्रधानस्य अभेदात् समस्यमाना राजपदार्थनिरूपितसम्बन्धाभावात् अस्य षष्ठ्यन्तस्य प्रथमानिर्दिष्टत्वाभावात् न पूर्णनिपातः इति तदर्थः। अत्र शेखरकाराणां विवरणं प्राक्कडारात् समासः इति सूत्रात् समासः इति पदम् अधिक्रियते अथवा अनुवर्तते। तत्र प्रथमाविभक्त्यन्तं यत् पदं प्रकृतसूत्रे सप्तम्यन्ततया विपरिणम्यते तेन समासे इत्यर्थः लभ्यते। समासे उपसर्जनं पूर्वं प्रयोज्यं प्राक् प्रयोज्यम् इत्यर्थः। अत्र प्रश्नः राज्ञः कुमार्याः राजकुमार्याः इतः पूर्वं मया उक्तम् अतीते पाठे राज्ञः कुमारी राजकुमारी तस्याः राजकुमार्याः इति प्रथमाविभक्त्यन्तेन समासः प्रसिद्धः। एवं परिनिष्ठितविभक्त्या अपि समासो अस्ति। यथा राजकुमार्याः इत्यस्ति चेत् राज्ञः कुमार्याः तावदेव, न तु राज्ञः कुमारी राजकुमारी तस्यैति न, परिनिष्ठितविभक्त्या समासोऽपि अस्ति। तत्र कुमारी शब्दस्यापि षष्ठ्यन्ततया जागृते श्रूयतां राज्ञः कुमार्याः राज्ञः इति यथा षष्ठ्यन्तं भवति कुमार्याः इति षष्ठ्यन्तं भवति इति हेतोः षष्ठी इति पदं सूत्रे षष्ठी इति सूत्रं षष्ठ्यन्तं पदं सुबन्धेन सह समस्यते। एतावत् अस्मिन् सूत्रे प्रथमविभक्तं नाम सुपा इति पदम् अत्र अधिक्रियते षष्ठ्यन्तं सुबन्धेन सह समस्यते विकल्पेन। अत्र प्रथमविभक्त्यन्तं पदं किं षष्ठी इति पदं। तादृशं षष्ठ्यन्तं लक्ष्ये किं वर्तते इत्युक्ते उभयमपि राज्ञः इत्यपि षष्ठ्यन्तमस्ति कुमार्य इत्यपि षष्ठ्यन्तं वर्तते। कदा परिनिष्ठितविभक्त्या समासः स्वीकार्य। अतः यथा राज्ञः इत्यस्य तत्र षष्ठ्यन्तत्वेन उपसर्जनसंज्ञायां पूर्णनिपातो भवति कुमार्याः इत्यपि षष्ठ्यन्तमिति हेतोः तस्य उपसर्जनत्वेन पूर्णनिपातः कुतो न इति प्रश्नः। समाधानोच्यते प्रधानस्य नाम षष्ठ्यर्थसम्बन्धानुयोगिभूतस्य कुमार्याः न पूर्णनिपातः कुतः इति चेत् षष्ठ्यन्तयोः समासे नाम परिनिष्ठितविभक्त्या समासः अस्ति इति अङ्गीकृतं। षष्ठ्यन्तयोः उभयोः समासे अर्थाभेदात् प्रधानस्य अपूर्वनिपातः अनयोः राज्ञः कुमार्याः इत्यनयोर्द्वयोर्मध्ये प्रधानभूतः अर्थः कः इत्युक्ते कुमार्याः इति प्रधानस्य न पूर्वनिपातः इति वार्तिकम्। एतावत् इदं वार्तिकस्वरूपं षष्ठ्यन्तयोः समासे अर्थाभेदात् प्रधानस्य अपूर्वनिपातः नाम अप्रधानस्यैव पूर्णनिपातः भवति प्रधानस्य तु पूर्णनिपातो नास्ति इति। अत्र भाष्यकारः अर्थश्च अभिन्नः इति कृत्वा प्रधानस्य पूर्णनिपातो न भविष्यति इति भाष्यम्। राज्ञः कुमार्याः धनं तत्र तु कुमार्याः इति षष्ठी धननिरूपितसम्बन्धे वर्तते न तु राजनिरूपितसम्बन्धे। अतः राज्ञः कुमार्याः धनमित्यत्र राजकुमारी धनम् इति तत्र भवति। षष्ठ्यन्तं राजनिरूपितसम्बन्धप्रतियोगिनो वाचकं न किन्तु अनुयोगिवाचकमेव। पुनः श्रुत अत्र षष्ठ्यन्तं राजनिरूपितसम्बन्धप्रतियोगिनः वाचकं नास्ति किन्तु अनुयोगिवाचकमेव वर्तते हेतोः न अत्र दोषः। अतः धनाद्यनुयोगिकस्वत्वादिसम्बन्धप्रतियोगिवाचकत्वेपि राजानुयोगिक
प्रतिसंबंध प्रतियोगिवाचकत्वं कुमार्यादौ नास्ति इति कुमार्याः न प्रथमा निर्दिष्टत्वम् अतः पूर्णिपातः न प्रवर्तते इति भाष्यकारणम् आशयः। शेखरकाराः वदन्ति न भाष्याशयम् एते विवृण्वन्ति अयं भावः षष्ठी इत्यादि सूत्रे येन सुबन्तेन समासः तदर्थनिरूपितसम्बन्धाद्यर्थकमेव षष्ठ्यन्तं गृह्यते तदेव च तत्र प्रथमानिर्दिष्टम् इति तदुक्तं कैयटेन राज्ञः पुरुषस्य इत्यत्र राजापेक्षया पुरुषः प्रधानमेव इति नासौ भिद्यते राजापेक्षया न व्यतिरिच्यते इत्यप्रधानस्यैव पूर्णिपातः इति कैयटेन उक्तम्। उक्तरीत्या अप्रधानषष्ठ्यन्तमेव तत्र प्रथमानिर्दिष्टं न तु प्रधानमिति तद्भावः यत्तु उपसर्जनसंज्ञा अन्वर्थत्वाद् अप्रधानस्यैवेति उपसर्जनं पूर्वम् इत्यत्र कैयटः तन्न इत्युक्तमेव इत्यलम् इति अत्र प्रकृतभाष्याशयः एवं कैयटाशयश्च अत्र वर्णितः। सम्प्रति नागेशोपाध्यायानाम् आशयः पङ्क्तिशः विवरिते येन सुबन्तेन नाम पुरुषादिना सुबन्तेन समासः षष्ठी तत्पुरुषसमासः तदर्थनिरूपितसम्बन्धाद्यर्थकं नाम तदर्थनिरूपिततादृशसम्बन्धप्रतियोगिवाचकमेव राजपदं पुरुषः इत्युक्ते कस्य अयं पुरुषः इत्युक्ते राज्ञः इति राजपदार्थः तत्र प्रतियोगित्वम् अन्वयति तदर्थनिरूपित नाम पुरुषपदार्थनिरूपित तादृशसम्बन्धप्रतियोगिवाचकं राजपदं तत्र षष्ठी तत्पुरुषविधायकशास्त्रे गृह्यते तदेव नाम राजपदमेव तत्र सूत्रे प्रथमा निर्दिष्टम्। अत्र कैयटः राज्ञः पुरुषस्य इत्यत्र राजापेक्षया पुरुषः प्रधानमेवेति नासौ भिद्यते इति नाम नासौ भिद्यते नाम न व्यतिरिच्यते इत्यर्थः। व्यतिरेकः अत्र भेदमूलकः सम्बन्धः व्यतिरेको नाम अत्र भेदमूलकः सम्बन्धः एवञ्च पुरुषः प्रधानभूतः कस्य पूर्णिपातः कस्य उपसर्जनसंज्ञा इत्युक्ते अप्रधानस्यैव इत्युक्तम्। अतः राजनिरूपितभेदनिबन्धनसम्बन्धवान् न भवति। एवं स्थिते उपसर्जनसंज्ञा अन्वर्थत्वात् अप्रधानस्यैव इति कैयटोक्तं न युज्यते। एतावत्पर्यन्तं कैयटोक्तम् अङ्गीकृतं किन्तु उपसर्जनसंज्ञा कुत्र भवति इत्युक्ते अन्वर्थत्वात् अप्रधानस्यैव इति कैयटाशयः यः वर्तते स तु न युज्यते। एतावता उपसर्जनं पूर्वं सूत्रार्थः सम्पन्नः। अनन्तरम् एकविभक्ति च पूर्णिपाते इति सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां प्रथमाध्यायस्य द्वितीयस्मिन् पादे चतुश्चत्वारिंशत्तममिदं सूत्रम् एकविभक्ति च पूर्णिपाते इति एकविभक्ति च अपूर्वनिपाते इति त्रिपदं सूत्रमिदम्। अत्र एका विभक्तिः यस्मिन् तत् एकविभक्ति इति नपुंसकलिङ्गे अन्यपद बहुव्रीहि समासः नपुंसकलिङ्गे। अपूर्णिपाते इत्यत्र पूर्वं निपातः पूर्णिपातः न पूर्णिपातः अपूर्णिपातः तस्मिन् अपूर्णिपाते इति। अस्मिन् सूत्रे प्रथमानिर्दिष्टं समासोपसर्जनम् इत्यतः उपसर्जनम् इति पदम् अनुवर्तते। एका नाम एकविभक्ति इत्यत्र एका नाम नियता विभक्तिः यस्मिन् तत् एकविभक्ति अनेकमनिपदार्थसूत्रेण बहुव्रीहि समासः। अपूर्वनिपाते नाम पूर्वनिपात अतिरिक्ते कार्ये उपसर्जनसंज्ञा प्रथमानिर्दिष्टम् इत्यतः समासे इति पदञ्च तत्र अनुवर्तते। अर्थाधिकारात् समासार्थम् अलौकिकं विग्रहवाक्यं समासः। अत्र समासो नाम साक्षात् यः समासः श्रूयते सः न किन्तु समासार्थं प्रदर्श्यमानं यत् अलौकिकं विग्रहवाक्यं तस्य अत्र ग्रहणं। तथा च विग्रहे
समासे इत्यपदमनूर्थं समासेन विग्रहे यत् नियतविभक्तिकं पदं तत् उपसर्जनसंज्ञं न तु तस्य पूर्वनिपातः। एतावता सूत्रद्वयं प्रथमानिर्दिष्टं समासोपसर्जनमिति सूत्रेणापि उपसर्जनसंज्ञा क्रियते। एकविभक्तिचापूर्वनिपाति प्रकृतसूत्रेणापि उपसर्जनसंज्ञा क्रियते। किन्तु उभयोर्मध्ये भेदः कः इत्युक्ते प्रथमानिर्दिष्टं समासोपसर्जनमिति सूत्रेण यत्र उपसर्जनसंज्ञा क्रियते तस्य पूर्वनिपातौ भवति उपसर्जनं पूर्वम् इति। एकविभक्तिचापूर्वनिपाति सूत्रेण यस्य उपसर्जनसंज्ञा क्रियते तस्य पूर्वनिपातः नास्ति इति इयान् भेदः। एतावता सूत्रद्वयेनापि यद्य उपसर्जनसंज्ञा विधीयते किन्तु इयान् अत्र भेदः। उदाहरणं प्रकृतसूत्रस्य अतिमालः एवं निष्कौशाम्बिः। अत्र प्रक्रियां किञ्चित् प्रदर्शयामः। मालाम् अतिक्रान्तः इत्यस्मिन्नर्थे अलौकिकविग्रहवाक्यं भवति माला अम् अति इति स्थिते अत्यादेः क्रान्ताद्यर्थे द्वितीयया इति वार्तिकेन प्रादिसमासः भवति। तेन समासत्वात् कृत्तद्धितसमासाश्च प्रादिसंज्ञा तेन सुपो धातुप्रादिसूत्रेण सुपः लुक्। इदानीं किं जातं माला अति। अत्र एकविभक्तिचापूर्वनिपाते विग्रहे नीतविभक्तिकं यत् पदमित्युक्ते यथा मालाम् अतिक्रान्तः मालाम् अतिक्रान्तं मालाम् अतिक्रान्तेन मालाम् अतिक्रान्ताय मालाम् अतिक्रान्तेभ्यः मालाम् अतिक्रान्तेषु इत्येवं रीत्या मालाम् इति तु नीतविभक्तिकं वर्तते। अतिक्रान्तः अतिक्रान्तम् इत्यादौ अनीतविभक्तिकमस्ति इति हेतोः तादृश अनीतविभक्तिकस्य पदस्य अपेक्षया मालाम् इत्यस्य नीतविभक्तिकत्वेन उपसर्जनसंज्ञायाम् अत्र अतिमाला इति स्थिते एकविभक्तिचापूर्वनिपाते इत्यनेन उपसर्जनसंज्ञा भवति। किन्तु पूर्वनिपातस्तु नास्ति इति पूर्वमेव उक्तम्। अतः अतिमाला इति यदा वर्तते इदानीम् उपसर्जनसंज्ञामाश्रित्य प्रकृतसूत्रेण उपसर्जनसंज्ञामाश्रित्य गोस्त्र्योरुपसर्जनस्य इति सूत्रेण माला इत्यत्र आकारस्य ह्रस्वः क्रियते। माल सुप्रत्ययोपसर्गे च अतिमालः। एवं निष्कौशाम्बिः कौशाम्ब्याः निष्क्रान्तः कौशाम्बी ङसि निस् इत्यत्र निर् इत्यत्र वा। इदानीं निरादेः क्रान्ताद्यर्थे पञ्चम्या इति वार्तिकेन प्रादिसमासः भवति। अत्रापि नाम कौशाम्बी अत्रापि कौशाम्ब्याः निष्क्रान्तः निष्क्रान्तं निष्क्रान्तेन निष्क्रान्तः निष्क्रान्ते चित्ते कौशाम्बी इति नीतविभक्तिकं पदम्। अनीतविभक्तिकं निश्चिततः नीतविभक्तिकस्य कौशाम्बी इति पदस्य प्रकृतसूत्रेण एकविभक्तिचापूर्वनिसूत्रोपसर्जनसंज्ञा तेन गोस्त्र्योरुपसर्जनसूत्रेण ह्रस्वः भवति निष्कौशाम्बि सुप्रत्यये ऋत्वे विसर्गे च कृते निष्कौशाम्बिः इत्येवं रीत्या अत्र प्रक्रिया भवति। एवं स्थिते अत्र परिनिष्ठितविभक्त्या समासः इत्यागतम्। प्रथमानिर्दिष्टम् इत्यतः अनुवृत्तं समासे इति तदर्थ विग्रहपरम् इत्याह विग्रहे इति पूर्वमुक्तं। प्रथमानिर्दिष्टं समासे उपसर्जनम् इत्यतः समासे इति पदमेव न वर्तते। तत्र समासे नाम समासार्थं यद् विग्रहवाक्यं तस्मिन् इत्यर्थः इति। नियतेति एकग्रहणात् अवधारणगर्भसमासलाभः नाम नीतविभक्तिकम् एव यत्पदमिति। निष्कौशाम्बिः इत्युदाहरणम्। परिनिष्ठितविभक्त्यापि समासे निष्क्रान्तं निष्क्रान्तेन इत्यादि क्रमेण तस्य अनीतविभक्तिकतया कौशाम्बी पदस्य तदपेक्षया नीतविभक्तिकत्वात् अनेन उपसर्जनत्वेन ह्रस्वत्वं परिनिष्ठितविभक्त्या समासे च इदमेव ज्ञापकम्। अयं पक्षः नाम परिनिष्ठितविभक्त्या समासीतपक्षः अस्ति इति असगोरदस्माभिर्निवेदितम्। अयं पक्षः तत्पुरुषे तुल्यार्थे इति सूत्रे भाष्ये वर्तते। प्रथमान्तेन समासः इति पक्षोऽपि अनेकमिति सूत्रे भाष्ये इति केचित्। अत्र नागेशोपाध्यायस्य आशयः प्रथमानिर्दिष्टम् इत्यतः अनुवृत्तं समासः लक्षणया विग्रहवाक्यपरम्। सूत्रे अत्र एकशब्देन नैयत्यं लभ्यते। एकः इत्युक्ते नियतः इत्यर्थः। अत एव नियतविभक्तित्वम् इत्यर्थः। उदाहरणं निष्कौशाम्बिः कौशाम्ब्याः निष्क्रान्तः इति प्रक्रिया प्राक् प्रदर्श्यते। परिनिष्ठितविभक्त्या समासः शास्त्रसम्मतः इत्यत्र इदं सूत्रं मानम्।
यतोहि कौशाम्ब्याः निष्क्रान्तं निष्कौशाम्ब्यं कौशाम्ब्याः निष्क्रान्तं निष्कौशाम्बिना कौशाम्ब्या निष्क्रान्तेन इत्येवं रीत्या परिनिष्ठविभक्त्या समासः वर्तते इति शास्त्रसम्मतः इत्यत्र इदं सूत्रं प्रमाणम्। अत एव पूर्वमुक्तं कौशाम्ब्याः निष्क्रान्तः निष्क्रान्त इत्यादि रीत्या विग्रहः। अत्र किं प्रमाणम् इति चेत् यद्यपि इदं सूत्रं प्रमाणम् इत्युक्तम्, अन्यदपि प्रमाणं तत्पुरुषे तुल्यार्थ तृतीया सप्तम्युपमानाव्यय द्वितीया कृत्याः इति सूत्रे भाष्ये अयं पक्षः प्रदर्शितः। सप्त एते पूर्वपदभूताः तत्पुरुषे प्रकृत्या भवन्ति तदर्थः। सप्त एते नाम तुल्यार्थकः शब्दः, तृतीयान्तः, सप्तम्यन्तः, उपमानवाचकः, अव्ययं, द्वितीयान्तं, कृत्यप्रत्ययान्तम्। तुल्यार्थ, तृतीयांत, सप्तम्यंत, उपमानवाचक, अव्ययबोधक, द्वितीयाविभक्त्यंत, कृत्यप्रत्ययान्ताः ये भवन्ति पूर्वपदभूताः तत्र तत्पुरुष समासे प्रकृत्या भवन्ति न प्रकृतिस्वरः तत्र भवति। यथा तुल्यश्वेतः, तुल्यश्चासौ श्वेतश्च कर्मधारे समासः, कर्मधारयोपि तत्पुरुष अंतर्भवति इति हेतोः अत्र तुल्य इति पूर्वपदम् अस्य प्रकृतिस्वरः विधीयते। एवं किरिकाणः, किरिणाकाणः तृतीयान्तं पदमिदम् अत्र किरि इत्यस्य अनेन सूत्रेण प्रकृतिस्वरः भवति इत्यर्थः। नागेशोपाध्यायः वदन्ति अत्र वार्तिकं तत्पुरुषे विभक्तिस्वरत्वे कर्मधारये प्रतिषेधः इति वार्तिकम्। परमं कारकं परमकारकं परमेण कारकेण परमकारकेण इति तत्पुरुषे विभक्तिस्वरत्वे कर्मधारये प्रतिषेधः। यथा परमञ्च तत्कारकञ्च परमकारकं परमेण कारकेण परमकारकेण इति उदाहरणं दत्तम्। अत्र कैयटः विशेषणसमासः न प्रथमान्तानामेव अपितु द्वितीयाद्यन्तानामपि। वस्तुतः पूर्वं बहुवारमिदमुक्तं प्रथमाविभक्त्यन्तेन समासः अस्माकं सर्वेषाम् अनुभवे वर्तते। परमञ्च तत्कारकञ्च परमकारकं तत्र नास्ति शङ्का, किन्तु भाष्ये परमेण कारकेण परमकारकेण परमे कारके परमकारके इत्येवं रीत्या साक्षात् तृतीयाविभक्त्यन्तेन एवं सप्तमीविभक्त्यन्तेन अतः परिनिष्ठितविभक्त्या समासः वर्तते इति। अत्र उद्योतकारः परिनिष्ठितविभक्त्या समासः इति पक्षस्यापि सत्वात् इति भावः स्पष्टं प्रदर्शयामास। अत्र भाष्यं सिद्धन्तु लक्षणप्रतिपदोक्तयोः प्रदोक्तस्यैव इति ग्रहणात्। वस्तुतः अत्र प्रसङ्गः कः इत्युक्ते वार्तिकारैः किमुक्तं परमकारकं परमकारकेण परमकारके इत्यत्र पूर्वोक्तसूत्रानुसारेण तुल्य इत्यादिना सूत्रेण तत्र प्रकृतिस्वरः प्राप्नोति, तस्य प्रतिषेधो वक्तव्यः इति किल वार्तिकं। भाष्यकाराः वदन्ति सिद्धन्तु लक्षणप्रतिपदोक्तयोः प्रदोक्तस्य ग्रहणात्। न भोः इदं वार्तिकं मास्तु, स्वरः अनभीष्टः वार्यते। कथं वार्यते इत्युक्ते प्रतिपदं यो द्वितीया सप्तमे तृतीया समासः तस्यात्र ग्रहणं। नाम तत्तत्पदमुच्चार्य यः समासो विहितः तस्यैव अत्र ग्रहणम्। अत्र तु परमेण कारकेण परमे कारके इत्यत्र लक्षणोक्तश्च अयं। द्वितीयान्तं वा सप्तम्यन्तं वा तृतीयान्तं वा कीदृशमिदं वर्तते इत्युक्ते लक्षणोक्तः अयम् इति हेतोः अत्र तु न स्वरस्य प्राप्ति इति हेतोः वार्तिकस्य आवश्यकते नास्ति। अनेकमन्यपदार्थी इति सूत्रे शेषपदसम्बन्धेन प्रथमान्तानामेव समास उचितः। एतावत् किं जातम् एतावत्पर्यन्तम् एतत्सूत्रभाष्यानुसारेण परिनिष्ठितविभक्त्या समासः शास्त्रसम्मतः इति। अनेकमन्यपदार्थे इति सूत्रे शेष इति पदस्य सम्बन्धः वर्तते हेतोः प्रथमान्तानामेव समास उचितः इत्यपि तत्र पक्षः वर्तते। त्रिगतस्तर्हि शेषग्रहणं यस्य त्रिकस्य अनुक्तः समासः सः शेषः कस्य प्रथमायाः इत्येवं प्रथमाविभक्त्यन्तेन समासः इत्यत्र अनेकमन्यपदार्थसूत्रस्थं भाष्यं प्रमाणम्। अनया रीत्या परिनिष्ठितविभक्त्या समासः इत्यत्र प्रथमाविभक्त्यन्तेन समास इत्यत्र च भाष्यं प्रमाणतया वर्तते इति
शेखरकारणमाशयः। एवं स्थिते परे तु अनेकमिति सूत्रे भाष्ये समासार्थविग्रहे प्रत्यासत्या समासापेक्षया नीतविभक्तिकस्य अनेनोपसर्जनत्वमुक्तं राज्ञः कुमारी राजकुमारी इत्यत्र परिनिष्ठितविभक्त्यापि समासस्य सत्वात् न तदपेक्षया कुमार्याः नीतविभक्तिकत्वमिति न तस्याः उपसर्जनत्वम् इत्युक्तम्। चित्रगुरित्यत्र च गोपदस्य अनेन उपसर्जनत्वम् अंगीकृत्य अनेकग्रहणं प्रत्याख्यातम्। बहूनां समासस्तु तद्धितार्थ इत्यनेन उत्तरपदे द्विगुविधानात् ज्ञापकात् सिद्ध इति च उक्तम्। एवञ्च उत्तरपदेन परिमाणिना इत्यपि प्रत्याख्यातम्। अतिप्रसङ्गस्तु अनविधानात् न तदुक्तम्। अनेकवचनम् उपसर्जनार्थे न वा एकविभक्तित्वात् इति। वार्तिककृता अन्वर्थत्व अनुक्तेः तद्रीत्या प्रयोजनवार्तिकं न वा इति तत्खण्डनं न वा एकविभक्तित्वात् इत्यनेन वार्तिकस्य खण्डनं। भाष्यरीत्या तु एतदप्राप्तिरेव अत्र इति बोध्यम्। अन्यथा चित्रगुरित्यस्य विग्रहे द्वयोरपि नीतविभक्तिकतया किमपेक्षं गोशब्दस्य नीतविभक्तिकत्वं स्यात्। यतः एकस्य अनीतविभक्तिकत्वे हि तदपेक्षम् अन्यस्य तत्त्वं वाच्यम्। शेखरकारस्य पङ्क्तिनामाशयः अनेकविध सूत्रे भाष्ये नाम अनेकमन्यपदार्थे सूत्रे भाष्ये समासापेक्षया नीतविभक्तिकस्य अनेन नाम एकविभक्त्यापोर्णिपाते इति सूत्रेण उपसर्जनसंज्ञा विहिता। राजकुमारी इत्यत्र परिनिष्ठितविभक्त्यापि समासाङ्गीकारेण तदपेक्षया नाम समासापेक्षया कुमार्याः नाम कुमारी शब्दस्य नीतविभक्तिकत्वं नास्ति इति न तस्य उपसर्जनत्वम्। एवं स्थिते चित्रगुः इत्यत्र गोपदस्य प्रकृतसूत्रेण उपसर्जनत्वम् अंगीकृत्य अनेकग्रहणं प्रत्याख्यातं भाष्ये। प्रसङ्गादत्र अनेकमन्यपदार्थसूत्रस्थं भाष्यं किञ्चित् परिशील्यते। अथ अनेकग्रहणं किमर्थम् इति प्रश्नः। समाधानम् अनेकवचनम् उपसर्जनार्थं प्रथमानिर्दिष्टं संसर्जनम् उपसर्जनसंज्ञा यथा स्यात् चित्रगुः शबलगुः न वा एतत् प्रयोजनम्। अनेकग्रहणम् अनावश्यकम्। कुत्र अनेकानुदार्थे किं कारणम् एकविभक्तित्वात् एकविभक्ति इति भविष्यति नाम एकविभक्तिचापूर्णसूत्रेण भविष्यति। चित्रगुः शबलगुः इति अत्र जावृते आलोक्यताम्। चित्राः गावः यस्य सः चित्रगुः चित्राः गावः यस्य तिष्ठन्ति चित्राः गावः यस्य सः चित्रगुः तं पश्य। चित्राः यस्य गावः तेन चित्रगुणा कृतं। चित्राः यस्य गावः तस्मै चित्रगवे देहि। चित्राः यस्य गावः तस्मात् चित्रगोः आनय। चित्राः यस्य गावः तस्य चित्रगोः स्वम्। चित्राः यस्य गावः तस्मिन् चित्रगो निधेः। चित्राः यस्य गावः तत्सम्बुद्धौ हे चित्रगो इति भाष्यम्। इत्थं चित्रगुः इत्यत्र उपसर्जनसंज्ञां प्रकृतसूत्रेण संसाध्य नाम एकविभक्तिचार्वणसूत्रेण संसाध्य अनेकग्रहणं तत्र प्रत्याख्यातम्। तत्र प्रश्नः भोः अनेकग्रहणस्य अन्यत् प्रयोजनं वर्तते। किं तत् इदं तर्हि प्रयोजनं बहूनां यथा स्यात् अनेकम् इति कथनेन बहूनां यथा स्यात् सुसूक्ष्मजटकेशेन सुनताजिनवाससा इति प्रयोगः दर्शितः। तत्र समाधानं एतदपि नास्ति प्रयोजनम् आचार्यप्रवृत्तिर्ज्ञापयति बहूनापि समासो भवति इति यदयम् उत्तरपदे द्विगुंशास्ति नाम उत्तरपदे परतः द्विगुसंज्ञाविधानेन किं भवति इत्युक्ते बहूनामपि समासो भवति। तद्धितार्थोत्तरपदसमाहारे च उत्तरपदे द्विगुसमासविधानेन इदं ज्ञाप्यते। बहूनां समासस्तु तद्धितार्थोत्तरपदसमाहारे च इति उत्तरपदे द्विगुविधानात् सिद्ध एव। अतः यदोपि नास्ति प्रयोजनमिति हेतोः अनेककरणं प्रत्याख्यातुं शक्यते। ततः प्रश्नः ज्ञापकत्वे राज्ञः कुमार्याश्च धनम् इत्यर्थे
ರಾಜಕುಮಾರಿ ಧನಂ ಇತಿ ಸ್ಯಾತ್ ಸಮಾಧಾನಂ ಅನಭಿಧಾನಾತ್ ನ ಪ್ರವರ್ತತೆ ಏವಂ ರೀತ್ಯ ನ ಪ್ರವರ್ತತೆ ಇತಿ ಶಿಷ್ಟಾನಾಂ ಪ್ರಯೋಗಾಭಾವಾತ್ ನ ಪ್ರವರ್ತತೆ ಇತ್ಯರ್ಥಃ. ಯಂ ಶಬ್ದಂ ಪ್ರತಿ ಯದುಪಸರ್ಜನಂ ಇತ್ಯೇವಂ ಅನ್ವರ್ಥತ್ವ ಅನುಕ್ತೇಃ ತದ್ರೀತ್ಯ ಪ್ರಯೋಜನ ವಾರ್ತಿಕಸ್ಯ ಅವಶ್ಯಕತೆ ನ ವಾ ಏತದಪಿ ವಕ್ತವ್ಯಂ ಇದು ವಾರ್ತಿಕ ಖಂಡನಂ. ಭಾಷ್ಯರೀತ್ಯಾ ತು ಬಹುವ್ರೀಹೌ ಏಕವಿಭಕ್ತಿ ಇತ್ಯಸ್ಯ ನ ಪ್ರಾಪ್ತಿಃ ಅನ್ಯಥಾ ಸಮಾಸಾಪೇಕ್ಷಯಾ ನಿಯುಕ್ತವಿಭಕ್ತಿಕತ್ವ ಅನಾಶ್ರಯಣೆ ಚಿತ್ರಗುಃ ಅತ್ರ ದ್ವಯೋರಪಿ ನೀತವಿಭಕ್ತಿಕತಯಾ ನಮ ಚಿತ್ರ ಪೂರ್ವೋಕ್ತಂ ಚಿತ್ರಾಃ ಪ್ರಥಮಾಂತಂ ಗಾವಃ ಪ್ರಥಮಾಂತಂ ದ್ವಯೋರಪಿ ನೀತವಿಭಕ್ತಿಕತಯಾ ಗೋಶಬ್ದಸ್ಯೈವ ತತ್ವಮಿತಿ ನೈವ ವಕ್ತುಂ ಶಕ್ಯತೆ. ಕುತಃ ಇತ್ಯುಕ್ತೆ ಏಕಂ ಅನೀತವಿಭಕ್ತಿಕಂ ಪದಂ ಭವತಿ ಚೇತ್ ತದಪೇಕ್ಷೆ ಇದಂ ನೀತವಿಭಕ್ತಿಕಂ ಇತಿ ಉಕ್ತಂ. ಉಭಯೋರ್ಯತ್ರ ಸಮಾನತ್ವಂ ತದಾನೀಂ ಏಕಸ್ಯ ಅನೀತವಿಭಕ್ತಿಕತ್ವೇ ಹಿ ಅನ್ಯಸ್ಯ ನೀತವಿಭಕ್ತಿಕತ್ವಂ. ಅತಃ ಅತ್ರ ಸಮಾಸಾಪೇಕ್ಷಮೇವ ನೀತವಿಭಕ್ತಿಕತ್ವಂ ಇತಿ ನಾಗೇಶೋಪಾಧ್ಯಾಯಸ್ಯ ಸಿದ್ಧಾಂತಃ. ಏವಂ ಸ್ಥಿತೆ ವಿಗ್ರಹಾಪೇಕ್ಷೆಯಾ ನೀತವಿಭಕ್ತಿಕತ್ವಂ ಏವ ವದಂತಿ ತೇಷಾಂ ಮಧ್ಯೆ ದೋಷಃ ಪ್ರದರ್ಶ್ಯತೆ. ಸಮಾಸಾಪೇಕ್ಷಂ ನೀತವಿಭಕ್ತಿತ್ವಮೇವ ಯುಕ್ತಂ ಆಶ್ರಯಿತುಂ ಅನ್ಯಥಾ ನಾಮ ವಿಗ್ರಹಾಪೇಕ್ಷಾ ನೀತವಿಭಕ್ತಿಕತ್ವ ಸ್ವೀಕಾರೆ ಸಭಾರ್ಯಃ ಇತ್ಯತ್ರ ಉಪಸರ್ಜನ ಹರಸ್ವ ಅನಾಪತ್ತಿಃ ಸಹ ಶಬ್ದಸ್ಯ ಅವ್ಯಯತಯಾ ವಿಭಕ್ತಿ ಮಾತ್ರಾಭಾವೇನ ಲುಕಃ ಅನುತ್ಪತ್ತೇರೇವ ಅನ್ವಾಖ್ಯಾನೇನ ಚ ಅನೀತವಿಭಕ್ತಿತ್ವ ಅಭಾವಾತ್ ತದಪೇಕ್ಷಣೀತವಿಭಕ್ತಿತ್ವಸ್ಯ ಭಾರ್ಯಯಾ ಇತ್ಯತ್ರ ಅಭಾವೇನ ಉಪಸರ್ಜನತ್ವ ಅನಾಪತ್ತಿಃ. ಮಮ ತು ಸಮಾಸಸ್ಯ ಅನೀತವಿಭಕ್ತಿತ್ವಾತ್ ತದಪೇಕ್ಷಂ ತತ್ವಮಸ್ತ್ಯೇವ ಇತಿ ನ ದೋಷ ಇತ್ಯಾಹುಃ. ಅತ್ರ ಸೂತ್ರೇ ನಿಯತವಿಭಕ್ತಿತ್ವಂ ಸಮಾಸಾಪೇಕ್ಷಮೇವ ನ ತು ವಿಗ್ರಹಾಪೇಕ್ಷಂ ಇತಿ ನಾಗೇಶ ಸಿದ್ಧಾಂತಃ. ಅನ್ಯಥಾ ನಮ ಯದಿ ವಿಗ್ರಹಾಪೇಕ್ಷಯಾ ನೀತವಿಭಕ್ತಿಕತ್ವಂ ಸ್ವೀಕ್ರಿಯತೆ ಚೇತ್ ಸಭಾರ್ಯಃ ಇತಿ ಶಬ್ದೇ ಹ್ರಸ್ವಃ ನ ಸ್ಯಾತ್. ಕಥಂ? ಭಾರ್ಯಯಾ ಸಹ ಇತ್ಯಸ್ಮಿನ್ನರ್ಥೆ ಭಾರ್ಯಾಟಾ ಸಹ ಇತಿ ಸ್ಥಿತೆ ತೇನ ಸಹೇತಿ ತುಲ್ಯಯೋಗೆ ಇದು ಸೂತ್ರೇಣ ಬಹುವ್ರೀಹಿ ಸಮಾಸಃ. ಪ್ರಾತಿಪದಿಕ ಸಂಜ್ಞಾ ಸುಬ್ಲುಕ್ ಇದಾನೀಂ ಪ್ರಕೃತಸೂತ್ರೇಣ ನಾಮ ಏಕವಿಭಕ್ತಿ ಚ ಪೂರ್ಣಿಪಾದಿ ಸೂತ್ರೇಣ ಉಪಸರ್ಜನತ್ವೇ ನಮ ಸಹ ಇತಿ ವರ್ತತೆ ಕಿಲ ಓಪಸರ್ಜನಸ್ಯ ಇದು ಸೂತ್ರೇಣ ಉಪಸರ್ಜನ ಸಂಜ್ಞಾ ಅಸ್ತಿ ಚೇತ್ ಗೋಸ್ತ್ರಿಯೋ ಉಪಸರ್ಜನ ಸೂತ್ರೇಣ ಭಾರ್ಯಾ ಇತ್ಯತ್ರ ಆಕಾರಸ್ಯ ಹ್ರಸ್ವಃ ಕ್ರಿಯತೆ ಸಹ ಭಾರ್ಯ ಇತಿ ಜಾತಂ. ತದನಂತರಂ ಓಪಸರ್ಜನಸ್ಯ ಇತಿ ಸೂತ್ರೇಣ ಸಹ ಇತಿ ಶಬ್ದಸ್ಯ ಸ್ಥಾನೆ ವಿಕಲ್ಪೇನ ಸಾದೇಶ ಕೃತೆ ಸಭಾರ್ಯ ಸುಪ್ರತ್ಯಯ ಸರ್ಗೇ ಚ ಸಭಾರ್ಯಃ ಸಾದೇಶಾಭಾವೆ ಸಹ ಭಾರ್ಯಃ ಇತಿ. ಅತ್ರ ಸಮಾಸಾಪೇಕ್ಷಣೀತವಿಭಕ್ತಿಗತ್ವಾಶ್ರಯಣಾದೇವ ಉಪಸರ್ಜನ ಹ್ರಸ್ವಃ. ಸಹ ಇತಿ ಅವ್ಯಯಂ ತತಃ ಅವ್ಯಯಾದಾಪ್ಸುಪ ಇತಿ ಸೂತ್ರೇಣ ಸುಬನುತ್ಪತ್ತಿರೇವ ಬೋಧ್ಯತೆ. ವಸ್ತುತಃ ಅವ್ಯಯಾದಾಪ್ಸುಪ ಸೂತ್ರಸ್ಯ ಅರ್ಥಃ ಇತ್ಯುಕ್ತೆ ನಾಮ ಲೋಪವಿಧಾಯಕಾನಿ ಲುಗ್ವಿಧಾಯಕಾನಿ ವಾ ಯಾವಂತಿ ಶಾಸ್ತ್ರಾಣಿ ಸರ್ವತ್ರಾಪಿ ಕೋರ್ಥ ಇತ್ಯುಕ್ತೆ ಅನುತ್ಪತ್ತಿಃ ಇತ್ಯೇವ ತತ್ರ ಬೋಧ್ಯತೆ. ಉತ್ಪನ್ನಸ್ಯ ತತ್ರ ಲೋಪಃ ನಾಶಃ ಇತಿ ಅರ್ಥಃ ನಾಸ್ತಿ. ಅತಃ ಅವ್ಯಯಾತ್ ಸುಪ್ ನ ಉತ್ಪದ್ಯತೆ ತಾವದೇವ ಅರ್ಥನ ತು ಯದವ್ಯಯಂ ಭವತಿ ತಸ್ಮಾತ್ ಸುಪ್ರತ್ಯಯಃ ಉತ್ಪದ್ಯತೆ ಉತ್ಪನ್ನಸ್ಯ ತಸ್ಯ ಅನೇನ ಸೂತ್ರೇಣ ಲುಕ್ ನಾಮ ಲೋಪಃ ನಾಮ ನಾಶಃ ಇತಿ ಅರ್ಥಃ ನಾಸ್ತಿ. ಸುಬನುತ್ಪತ್ತಿರೇವ ಬೋಧ್ಯತೆ ತೇನ ನೀತವಿಭಕ್ತಿತ್ವಮೇವ ವರ್ತತೆ ಇತಿ ಭಾರ್ಯಯಾ ಇತ್ಯತ್ರ ವಿಗ್ರಹಾಪೇಕ್ಷ ನೀತವಿಭಕ್ತಿಗತ್ವ ಅಭಾವೇನ ಹ್ರಸ್ವೋ ನ ಸ್ಯಾತ್. ನಾಮ ಉಭಯೋರಪಿ ನೀತವಿಭಕ್ತಿಗತ್ವಸ್ತಿ ಇತಿ ಹೇತೋಃ ಉಪಸರ್ಜನ ಸಂಜ್ಞಾ ಅಭಾವೆ ಭಾರ್ಯಾ ಶಬ್ದೇ ಹ್ರಸ್ವಃ ನ ಸ್ಯಾತ್. ಸಿದ್ಧಾಂತೆ ನಾಗೆ ಸಿದ್ಧಾಂತೆ ತು ಸಮಾಸಸ್ಯ ಅನೀತವಿಭಕ್ತಿತ್ವಾತ್ ನ ದೋಷಃ. ಸಮಾಸಃ ಅನೀತವಿಭಕ್ತಿ ಹೇತೋಃ ತತ್ರ ದೋಷಃ ನಾಸ್ತಿ. ಸಭಾರ್ಯಃ ಇತ್ಯತ್ರ ಉಪಸರ್ಜನ ಹ್ರಸ್ವೋಪಿ ಸಿದ್ಧ್ಯತಿ ಅನ್ಯದಪಿ ಕಾರ್ಯಂ ಸಿದ್ಧ್ಯತಿ. ಅನಯಾ ರೀತ್ಯಾ ಅಸ್ಮಿನ್ ಪಾಠೆ ಉಪಸರ್ಜನಂ ಪೂರ್ವಂ ಇತಿ ಸೂತ್ರಾರ್ಥಃ ವಿಚಾರಿತಃ. राज्ञः कुमार्याः इत्यत्र परिनिष्ठितविभक्त्या समासे कुमारी शब्दस्य पौर्णिपातिपत्यवारणं ततः एकविभक्तिचापौर्णिपसूत्रार्थः विचारितः परिनिष्ठितविभक्त्या प्रथमान्तेन च विग्रहे भाष्य प्रामाण्यं
नागेशसिद्धान्ते समासापेक्षया नीतोभक्तिकस्य उपसर्जनसंज्ञा न तु विग्रहवाक्यापेक्षया इति निरूपितम्। अन्यथा सभारि इत्यत्र ह्रस्व अनापत्तिः इत्येवमाद्याः अंशाः विस्तरेण अत्र निरूपिताः इति शम्।